श्री आदिशेषस्तवम् श्रीमद्विष्णुपदाम्भोज पीठायुतफणातलम् शेषत्वैकस्वरूपं तम् आदिशेषमुपास्महे अनन्तां दधतं शीर्षैः अनन्तशयनायितम् अनन्ते चापदे भान्तं तम् अनन्त उपास्महे शेषे श्रियः पतिस्तस्य शेषभूतं चराचरम् प्रथमोदाहृतिं तत्र श्रीमन्तं शेषमाश्रये वन्दे सहस्रस्थूणाख्य श्रीमहामणिमण्डपम् फणासहस्ररत्नौघैः दीपयन्तं फणीश्वरम् शेषः सिंहासनीभूत्वा छत्रयित्वा फणावलिम् वीरासनेनोपविष्टे श्रीशेऽस्मिन्नधिकं बभौ पर्यङ्कीकृत्य भोगं स्वं स्वपन्तं तत्र माधवम् सेवमानं सहस्राक्षं नागराजमुपास्महे शरदभ्ररुचिः स्वाङ्क शयितश्यामसुन्दरा शेषस्य मूर्तिराभाति चैत्रपर्वशशाङ्कवत् सौमित्री भूय रामस्य गुणैर्दास्यमुपागतः शेषत्वानुगुणं शेषः तस्यासि नित्यकिङ्करः अत्वा लोकान् लयाम्बोधौ यदाशिषयिषुर्हरिः वटपत्रतनुः शेषः तल्पं तस्याभवत्तदा पादुकीभूतरामस्य तदज्ञां परिपालयन् पारतन्त्र्येति शेषे त्वं शेषातां जानकीमपि चिरं विहृत्य विपिने सुखं स्वपितुमिच्छतोः सीता राघवयोरासेदुपधानां फणीश्वरः देवकी गर्भमाविश्य हरेस्त्रातासि शेषभोः सत्सन्तानार्थिनस्तस्मात् त्वत्प्रतिष्ठां वितन्वते गृहीत्वा स्वशिशुं याति वसुदेवे व्रजं द्रुतं वर्षत्रीभूय शेषत्वं तं रिरक्षिषुरन्वगाः प्रसूनद्भिः फणारत्नैः निकुञ्जे भूय भोगिराट् राधामाधवयोरासीत् सङ्केतस्थानमुत्तमम् भगवच्छेषभूतैस्त्वम् अशेषैः शेषगीयसे आदिशेष इति श्रीमान् सार्थकं नाम ते ततः अनन्तश्चास्मि नागानाम् इति गीतासु सन्नुतः अनन्तोऽनन्तकैङ्कर्य सम्पदाप्येत्यनन्तताम् अहो विविधरूपेष्यः शेषः श्रीपतिसेवनात् सहस्रशीर्षोऽनन्तोऽभूत् सहस्राक्षः सहस्रपात् हरेः श्रीपादचिह्नानि धत्ते शीर्षै फणीश्वरः चिह्नानि स्वामिनो दासैः धर्तव्यानिति बोधयन् अनन्तसेविनः सर्वे जीर्णां स्वचमिवोरगः विमुच्य विषयासक्तिं शेषत्वे कुर्वते रतिं श्रीशनाय साहस्रीं युगपत्परिकीर्तयन् सहस्रवदनः श्रेयो नूनं विरसनोऽभवत् अन्योन्यवैरमुत्सृज्य फणीश्वर खगेश्वरौ शयनं वाहनं विष्णोः
अभूतां त्वत्पदाश्रयौ वपुः शब्दमनो दोषान् निरस्य श्रुतिगोचरम् दर्शयन्तं परब्रह्मं तं शेषं समुपास्महे शेषतल्पेन रङ्गेशः शेषाद्रौ वेङ्कटेश्वरः हस्तिकाळेश्वरः शेषभूषणेन विराजते भवत्पादुकात्वं ते महत्त्वापादुको गुणः शिरसा धारयन्ति त्वां भक्त्या शेषयः समे भागवतः शेषतायाः महत्त्वामावेदयन्नयं शेषः गुरुरस्य वामपादे विष्णोर्वाहस्य वीरकटकमाभूत् शेषः पीताम्बरं विष्णोः तद्विष्णुर्धृतमम्बरं शेषवस्त्रमिति ख्यात्य भक्तसम्मान्यतां गतं दुर्मतिं जननीं त्यक्त्वा श्रीपतिं शरणं गतः तेन दत्त्वा भयोन्नन्तः तस्यासे नित्यकिङ्करः गर्गाय मुनये ज्योतिर्विद्यां यः समुपादिशत् देवर्षिगणसम्पूज्यं तम् अनन्त उपास्महे वन्देऽनन्तं मुदा भान्तं रुचाश्वेतं सुरार्चितं हरिपादाब्जशरणं तदीयास्याब्जतोषणं श्रीमते विष्णुभक्ताय शङ्खचक्रादिधारिणे वारुणीकीर्तिसहिताय अनन्तायास्तु मङ्गलम् इमं स्तुतिम् अनन्तस्य भक्त्या नित्यं पठन्ति ये सर्पबाधा न तेषां स्यात् पुत्रिणः स्युः हरेः प्रियाः इति श्री आदिशेषस्तवं सम्पूर्णम्।